इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका निधिः तिवारी। आदौ मुख्यवार्ताः। प्रशासनेन एकं राष्ट्रम् एकं निर्वाचनम् इत्यनेन सम्बद्धं विधेयकद्वयम् अद्य लोकसभायां प्रस्तुतम्। विपक्षिदलैः विरोधः कृतः, अपि च संविधानस्य संरचनागत आधारे कठोरप्रहारः ख्यापितः। राज्यसभया अद्य भारतीय संविधानस्य 75 वर्षाणां गौरवशाली यात्रायां समायोजिता विशिष्टा चर्चा अग्रे समारब्धा। केन्द्रीय मन्त्री जगत्प्रकाश नड्डाः अवदत् यत् प्रशासनं संवैधानिक मूल्यानां रक्षणार्थं प्रतिबद्धं वर्तते। प्रधानमन्त्रिणा नरेन्द्रमोदिना अद्य राजस्थानस्य जयपुरे आयोजिते कार्यक्रमे 46 सहस्रकोटि रूप्यकाणां 24 परियोजनानाम् उद्घाटनं लोकार्पणं च विहितम्। भारतीय ऋतुविज्ञान विभागेन पश्चिम हिमालयीय क्षेत्रे राजस्थान, पञ्जाब, हरियाणा चेत्यादिषु प्रदेशेषु च तीव्रशीततरङ्गस्थितेः पूर्वानुमानं कृतमस्ति। अपि च बॉर्डर गावस्कर ट्रॉफी इत्येतस्याः प्रतिस्पर्धायाः तृतीयायां क्रिकेट निकषस् मालिकायां भारतम् ऑस्ट्रेलिया देशस्य विरुद्धं फॉलो ऑन इत्येनं वैकल्पिक नियमं दूरीकृतवान्। अथ वार्ताः विस्तरेण। एकं राष्ट्रम् एकं निर्वाचनम् इत्यनेन सम्बद्धं विधेयकद्वयम् अद्य लोकसभायां प्रस्तुतम्। केन्द्रीय विधिमन्त्री अर्जुन राम मेघवालः 29,100तमं संविधानं 24,200तमं संशोधन विधेयकम् अथ च संशोधितं केन्द्रशासित प्रदेश विधेयकं सदनस्य सम्मुखे स्थापितवान्। विधिमन्त्रिणा यथा विधेयकं सदनमध्ये स्थापितं तावत् विपक्षिदलैः मतविभाजनम् अभ्यर्थितम्। 69,200 सदस्यैः विधेयकप्रस्तुतेः पक्षे, अपि च 98,100 सदस्यैः विरोधे मतं प्रकटितम्। कांग्रेस, टीएमसी, शिवसेना, उद्धव ठाकरे समूहस्य मार्क्सवादी कम्युनिस्ट पार्टी इत्येतानि दलानि समेत्य अन्यैः विपक्षदलैः विधेयकस्यास्य विरोधः कृतः। सहैव संविधानस्य संरचनागत आधारे कठोरप्रहारः ख्यापितः। श्री मेघवालः विपक्षिदलानाम् आरोपानां खण्डनं कृत्वा प्रतिपादितवान् यत् विधेयकमेतत् संविधानस्य आधारगत संरचनां विरुध्य नैव स्थीयते इति। असौ विधेयकद्वयं संयुक्त संसदीय समितिं प्रति प्रेषयितुं प्रस्तावं प्रस्तुतवान्। कांग्रेसदलस्य मनीष तिवारी उक्तवान् यत् एते विधेयके संविधानस्य मूल संरचनाम् उल्लङ्घयतौ। टीएमसी दलीयः नेता कल्याण बैनर्जी इत्येषः उक्तवान् यत् आभ्यां विधेयकाभ्यां राज्य विधानसभासनानां स्वायत्तता प्रभाविता भविष्यति। अत्रान्तरे केन्द्रीय गृहमन्त्री अमित शाहः प्रोक्तवान् यत् यदा एकं राष्ट्रम् एकं निर्वाचनमिति विधेयकं समागतं तावत् प्रधानमन्त्री नरेन्द्रमोदी सूचितवान् यत् विधेयकमिदं संयुक्त संसदीय समितिं प्रति प्रेषणीयमिति। राज्यसभया अद्य भारतीय संविधानस्य 75 वर्षाणां गौरवशाली यात्रायां समायोजिता विशिष्टा चर्चा अग्रे समारब्धा। सदनस्य नेता केन्द्रीय मन्त्री च जगत्प्रकाश नड्डाः चर्चायां भागग्रहणन् अवदत् यत् भारतं न केवलं बृहत्तमः प्रजातान्त्रिक देशो विद्यते, अपितु लोकतन्त्रस्य जननीत्वेनापि अस्ति इति। असौ समुदीरितवान् यत् भारतीय लोकाचारानुसारी लोकतन्त्रे स्वतन्त्रता, समानता, समावेशिता च अन्तर्निहिताः वर्तन्ते, या हि देशस्य नागरिकान् सम्मानजनकस्य जीवनस्य अधिकारं प्रददाति। एतदर्थं तस्य प्रशासनं पूर्णतया समर्पितमस्ति, अपि च देशः संविधानसभायाः समेषां सदस्यानां ऋणी अपि अस्ति, ये भारतीय संविधानाय आकारं प्रदत्तवन्तः। On 5th of August 2019, abrogated Article 370, निरस्त कर दिया। सब लोग आके यहाँ बैठे हुए थे धरने पर। इतिहास इस बात का गवाह है कि आप किस कानून के लिए धरना दे रहे थे, किस कानून का विरोध कर रहे थे, किस लिए विरोध कर रहे थे। आज आदरणीय प्रधानमंत्री जी को मैं बहुत बहुत सिर से बधाई देता हूँ कि उनके सूझबूझ के कारण आज जम्मू कश्मीर भारत का अभिन्न अंग बन गया।
संस्कृत वार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज़ ऑन AIR इति चलदूरभाषीयतन्त्रांशे अपि समुपलब्धो भविष्यति। प्रधानमन्त्रिणा नरेन्द्रमोदिना अद्य राजस्थानस्य वर्तमान सर्वकारस्य एकवर्षस्य पूर्त्यवसरे जयपुरे आयोजिते कार्यक्रमे भागः भजितः। कार्यक्रमेऽस्मिन् असौ ऊर्जा मार्ग रेलमार्ग जल चेत्यादिभिः विषयैः सम्बद्धानां 340,640 कोटिरूप्यकाणां 24 परियोजनानाम् उद्घाटनं लोकार्पणं च विहितवान्। जनसभाम् एकां सम्बोधयन् प्रधानमन्त्री राजस्थानस्य सर्वांगीण विकासाय सर्वकारस्य प्रतिबद्धतां रेखांकितवान् तथा च राज्ये प्रगतेः त्वरिततायै डबल इंजन इति सर्वकारस्य भूमिकायाः उपरि बलं प्रदत्तवान्। अस्मिन् कार्यक्रमे राजस्थानस्य मध्यप्रदेशस्य च मुख्यमन्त्रिणौ अपि भागं गृहीतवन्तौ। प्रधानमन्त्रिणा मोदिना प्रोक्तं यत् राजस्थानस्य विकासाय डबल इंजन इति सर्वकारः नैरन्तर्येण कार्यं कुर्वन्नस्ति तथा च एकवर्षः परिणामोत्कर्षः कार्यक्रमस्य भागत्वेन जयपुरे प्रमुख विकास परियोजनानाम् उद्घाटन शिलास्थापन समारोहे च अनेन सन्तुष्टिः प्रकटिता। आज यहाँ 45-50 हजार करोड़ रुपए से अधिक के प्रोजेक्ट का लोकार्पण और शिलान्यास हुआ है। ये प्रोजेक्ट राजस्थान में पानी की चुनौती का स्थायी समाधान करेंगे। ये प्रोजेक्ट राजस्थान को देश के सबसे कनेक्टेड राज्यों में से एक बनाएंगे। इससे राजस्थान में निवेश को बल मिलेगा, रोजगार के अनगिनत अवसर बनेंगे। राजस्थान के टूरिज्म को, यहाँ के किसानों को, मेरे नौजवान साथियों को इससे बहुत फायदा होगा। भारतीय ऋतुविज्ञान विभागेन पश्चिम हिमालयीय क्षेत्रे राजस्थान, पञ्जाब, हरियाणा चेत्यादिषु राज्येषु च तीव्र शीत तरंगस्थितेः पूर्वानुमानं कृतमस्ति। आकाशवाण्या सह विशेष वार्तालापे भारतीय ऋतुविज्ञान विभागस्य वरिष्ठ वैज्ञानिकः सोमासेन रायः प्रोक्तवती यत् एतेषु क्षेत्रेषु तीव्र शीत तरंगस्थितेः गाम्भीर्यम् आगामिनं 7 दिवसपर्यन्तं द्रष्टुं शक्यते। केन्द्रीय प्रदूषण नियन्त्रण मण्डलस्य अनुसारं राष्ट्रिय राजधान्यां वायु गुणवत्ता सूचकाङ्कः 400 अंकात् अधिकः अस्ति, येन कारणेन वायु गुणवत्ता गम्भीरवर्गे अस्ति। प्रदूषण स्तरस्य तीव्र वृद्धेः अनन्तरं वायु गुणवत्ता प्रबन्धनायोगेन दिल्ली राष्ट्रिय राजधानी क्षेत्रे ग्रैप इत्येतस्याः योजनायाः 4th चरणं कार्यान्वितं कृतमस्ति। प्रदूषणस्य वर्धमानस्तरस्य कारणात् दिल्लीनगरस्य सर्वे प्राथमिकविद्यालयाः यावत् अग्रे निर्देशाः न प्राप्यन्ते तावत् कक्षासञ्चालनस्य विधिद्वयं स्थाप्यन्ते। प्रशासनेन कृषकाणाम् आयवर्धनाय 6-सूत्रीय रणनीतिः निर्मितास्ति। कृषि कृषक कल्याण मन्त्री शिवराज सिंह चौहानः अद्य लोकसभायाम् एकस्य प्रश्नस्य प्रत्युत्तरे अवदत् यत् प्रयत्नानां परिणामाः सम्मुखे आयान्ति इति। हमने 6 सूत्रीय रणनीति बनाई है। पहला, उत्पादन बढ़ाना, दूसरा, उत्पादन की लागत कम करना, तीसरा, उत्पादन के ठीक दाम देना, अगर प्राकृतिक आपदा आए तो नुकसान की भरपाई करना, पांचवा, कृषि का विविधीकरण और छठवां, जैविक और प्राकृतिक खेती को प्रोत्साहन। और 2019 में प्रधानमंत्री जी ने एक क्रांतिकारी फैसला किया कि फसलों के दाम जो उत्पादन की लागत है उस पर कम से कम 50% लाभ देकर घोषित किए जाएंगे और तब से घोषित हो रहे हैं लगातार। केन्द्रीय युव विषयक क्रीडा मन्त्री मनसुख माण्डविया इत्ययम् अद्य नवदिल्ल्यां फिट इंडिया साइक्लिंग ट्यूजडेज इत्येतत् द्विचक्रिकाभियानाय हरितध्वजं प्रदर्शितवान्। अत्रावधौ असौ समुचित स्वास्थ्यस्य महत्वं प्रबलतया प्रतिपादयन् उक्तवान् यत् केवलम् एकः स्वस्थ समाजः एव एकस्य समृद्ध राष्ट्रस्य विकासं कर्तुं शक्नोति इति। भारतं विश्वे स्मार्टफोन इत्येतस्य स्मार्ट दूरभाषस्य तृतीयः बृहत्तमः निर्यातकः देशः समभवत्। 19-2000 तमे वर्षे भारतं 23 तमे स्थाने स्थितम् आसीत्।
बॉर्डर गावस्कर ट्रॉफी इत्यस्याः प्रतिस्पर्धायाः तृतीयायां क्रिकेट निकषस्पर्धायां भारतम् ऑस्ट्रेलियादेशस्य विरुद्धं वैकल्पिक नियमं दूरीकृतवान् इति वार्ताः।